प्राप्तवन्तः। तदेव तृतीयचन्द्रयानस्य सफलतायाः कारणं भवति। कोटिभारतीयानां या प्रार्थना आसीत् सा सफला अभवत्। भारतस्य त्रिवर्णध्वजः चन्द्रस्य दक्षिणभागे राराजते। तस्य क्षेत्रम् अति दुस्तरं क्षेत्रम्। एतावत्पर्यन्तं तत्र कोऽपि पादं न स्थापितवान्। अस्माकं कृते एषः महापीठः विद्यते। यदि धैर्यं विद्यते चेत् सः सफलत्वं प्राप्नोति। तदेव धैर्यं सर्वत्र साधनम् इति उक्ताः अस्माकं प्राचीनः। अस्माकं तृतीयचन्द्रयाने प्रेषितं यत् यन्त्रं प्राज्ञा इति नाम्ना विद्यते तत् चन्द्रे किम् अस्ति इति अध्ययनं करोति। एतावत्पर्यन्तं चन्द्रे अल्युमिनियं गन्धकम् एवम् अन्ये च विद्यन्ते इति सूचना प्रेषिता। वैज्ञानिकानाम् अग्रिमाः परियोजनाः अपि सफलाः भविष्यन्ति इत्युक्त्वा अहं विरमामि। धन्यवादः।